कुरुक्षेत्रे युयुत्सवः कौरवाः युद्धाय सन्नद्धाः वर्तन्ते। पाण्डवाः अपि युद्धाय सन्नद्धाः वर्तन्ते। तदा अर्जुनः श्रीकृष्णम् उद्दिश्य एवं वदति, हे कृष्ण, हे पार्थ, अहं युद्धं कर्तुं न शक्ष्यामि। यतोहि आचार्याः, पितरः, पौत्राः, पितामहः, मातुलाः, स्वसुराः, स्यालाः सर्वे सम्बन्धिनः वर्तन्ते। सर्वे मामकीनाः एव, सर्वे मम बान्धवाः एव, सर्वे मम श्रेयोभिलाषिणः एव। अतः अहं युद्धं कर्तुं न शक्नोमि इत्यवोचत्। तदा श्रीकृष्णः अर्जुनम् उद्दिश्य, हे पार्थ, यदि एते सर्वेपि तव बान्धवाः, यदि एते सर्वेपि तव श्रेयोभिलाषिणः, तर्हि कुत्र भवेयुः एते सर्वेपि? तव पृष्ठे खलु भवेयुः, अथवा तव पार्श्वे खलु भवेयुः? परन्तु अधुना एते सर्वेपि कुत्र सन्ति? तव पुरतः त्वया सह योद्धुं सन्नद्धाः वर्तन्ते। एते तव श्रेयोभिलाषिणः वा? एते तव बान्धवाः वा? अतः केवलं रक्तसम्बन्धमात्रेणैव एते मामक्काः, एते मम बान्धवाः, एते मम श्रेयोभिलाषिणः इति कदापि न चिन्तनीयम्। सुखदुःखेषु ये अस्माभिः सह वर्तन्ते भविष्यन्ति च, ते एव वस्तुतः बान्धवाः, अस्माकं श्रेयोभिलाषिणः। अवगतं खलु? अभिप्रेतः अर्थः कः इति? धन्यवादः।